उदाष्टन्दरेकाणे समुद्रस्य गुहाये गन्धशोभलङ्करणात् अक्षतां समर्पयामि। ॐ भूमिर्भूम्याद्योर्वरिणान्तरिक्षं महित्वा उपस्थे तें देवैते अग्निमन्नादमन्ना यायादते आयुङ्गो अपृष्टिरक्रमे दशनन्मातरं पुनः पितरं च प्रजं स्तोः त्रिगं श्रद्धामविराजते वाक्पतङ्गायशिष्टये प्रत्यस्यावहद्युभिः अस्य प्राणादपानं पश्यतिलोचना व्याख्यान्महिषस्वः यत्त्वा कृत्वा परोपमन्युना यदवर्थासकल्पमग्ने तत्तोपनस्तोद्वेपयामसे यत्ते मन्यप्रहृतस्य पृथवे मणदद्वसे आदित्या विश्वे तद्धेवा वसवर्चस् समावरह्ण मेदिनीं देवे वसुन्धरस्य दशदा देवे वासवे ब्रह्मवर्चसा पितॄणागं